श्री संतराम महाराज की जय। ओ विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगदहिताय नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। योगी व्यूहै कवन्द्यं प्रथितमपि गुणैः सेवितं लोकसंघैः दत्तात्रेयावतारं कलियुगजजने व्योवदं तं सुयोगम् तिष्ठं तं सिद्धियुक्तं मुनिगणनमिदं पार्थिवै वन्द्यमानं शान्तं श्रीसंतरामं प्रणतजनमनो विष्टदं नित्यमीडे। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिभिर्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं। ओम नमो भगवते वासुदेवाय श्री विष्णोर् दिव्य सहस्रनाम स्तोत्रं श्री गोपाल कृष्णाय नमः। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभु विष्णवे नमः। समस्त भूतानां आदि भूताय बुद्धे अनेक रूप रूपाय विष्णवे प्रभु विष्णवे। वैशंपायन उवाच श्रुत्वा धर्मान शेषेण पावनानि च सर्वस युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः त्वमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुन्मस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम्।
लोकाध्यक्षं सुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं मदभूतं सर्वभूतभवद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ॐ नमो भगवते वासुदेवाय ॐ विश्वं विष्णुरषट्कारो भूतभव्यभवत्प्रभुः भूतकृतभूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणुर्भूतादीनि द्रव्ययः सम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महस्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमर प्रभु विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरोद्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रदर्दनः प्रभूत श्री ककुबधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेतः प्रजाभव अह संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धि सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोग विनिश्रुतः वसुर्वसुमनाः सत्यः समात्मा समितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि सुजिश्रवा अमृतसाश्रुतस्थाणुर्वरारोहो महातपाः सर्वगः स्रविदभानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयोदेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांसु रमोगः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादिदृक् महेश्वासो महीभर्ता श्रीनिवास सुतां गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिदमनोहंस सुपर्णो भुजगोत्तमः हिरण्यनाभ सुतपाः पद्मनाभ प्रजापतिः अमृत्यो शरद्रक्सिंह सन्धाता सन्धिमांसिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्भिः
वाचस्पतिरुदारधिः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रवर्तनः अह संवर्तको वन्नि रनिलो धरणीधर सुप्रसाद प्रसन्नात्मा विश्वदृग विश्वभुग्विभो सत्कर्ता सत्कृतः साधुर्जन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्युति सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधन वृषाय वृषभो विष्णु वृषपर्वा वृषोदर वर्धनो वर्धमानश्च विविक्तः श्रुति सागर सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूप सिपिविष्ट प्रकाशन ओजस्तेजोद्युतिदर प्रकाशात्मा प्रतापन रुद्धस्पष्टाक्षरो मंत्र चंद्रांसुर भास्कर द्युति अमृतांशुद्भवो भानु शशबिंदु सुरेश्वर औषधम जगत सेतु सत्य धर्म पराक्रम भूत भव्य भवन्नाथ पवन पावनो नल काम काम कृत्कांत काम काम प्रद प्रभु युगादि कृद्युगावर्तो नैकमायो महाशन अद्रश्यो व्यक्त रूपश्च सहस्रजीत नंदजीत इष्टो विशिष्ट शिष्टेष्ट शिखंडे नहुषो वृष क्रोध क्रोध कृत्कर्ता विषबाहुर्महीधर अच्युत प्रतित प्राण प्राणदो वासवानुज अपाम निद्रधिष्ठान मप्रमत्त प्रतिष्ठितः स्कंद स्कंद धरो धुर्यो वरदो वायुवाहन वासुदेवो बृहद भानुरादिदेव पुरंदर अशोकस्तारणस्तार सुरशौरीर्दनेश्वर अनुकूल शतावर्त पद्मी पद्मनिभेक्षण पद्मनाभोरविन्दाक्ष पद्मगर्भ शरीरभृत् महद्विवृद्धो वृद्धात्मा महाक्षो गरुडध्वज अतुलस्सरभो भीम समयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिंजय विक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानमिताशन उद्भव क्षोभणो देव श्रीगर्भ परमेश्वर करणम कारणम कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थान संस्थान स्थान दद्रुव परद्भिः परम स्पष्ट स्तुष्ट पुष्ट सुवेक्षण रामो विराम विरजो मार्गो नेयो नयो नय विरह शक्तिमदाम श्रेष्ठो धर्मो धर्म विदुत्तम वैकुंठ पुरुष प्राण प्राणद प्रणव पृथु हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरधोक्षज ऋतु सुदर्शन काल परमेष्टि परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिण विस्तार स्थावरस्थाणु प्रमाणम विजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महाधन अनिर्विण्णस्थविष्टो भूर्धर्मयूपो महामख नक्षत्रनेमिर्नक्षत्रि क्षम क्षाम समीहन यज्ञ इद्यो महेजश्च क्रतुः सत्रम् सदाम् गतिः सर्वदर्शि विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुख सूक्ष्म सुघोष सुखदसृहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन समशो व्यापी नैकात्मा नैक कर्म कृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर धर्मगुप्त धर्मकृत धर्मी सद सत्यमक्षरम अविज्ञाता सहस्रांसुर विधाता कृत लक्षण गवस्ति नेमी सत्वस्थ सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देववृत् गुरुः उत्तरो गोपतिर्गोप्ता ज्ञान गम्य पुरातन शरीर भूत भोक्ता कपिन्द्रो भूरि दक्षिण सोम पोमृतव सोम पुरुजित पुरुषोत्तम विनयो जय सत्य संधो दाशारो सातु दंपति
जीवो विनयिता साक्षी मुकुंदो अमित विक्रम अंभो निधिरनंतात्मा महोदधिशयोऽन्तकः अजो महारस्वाभाव्यो जिता मित्रः प्रमोदनः आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदनीपतिः त्रिपदत्रिधिषादक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविंद सुषेण कनकांगदि गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधर वेदः स्वांगित कृष्णो दृढ़ संकर्षणच्युत वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगहानंदी वनमालिहलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गति सत्तमः सुधन्वा खंड परशुर्दारुणो द्रविण प्रद दिविश्रुश्रोद्रग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं विशग् सन्न्यास कृच्छमः शांतो निष्ठा शांतिः परायणः शुभांग शांतिदः स्रष्टा कुमुदः कुलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रिय अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवक्षवक्षा श्रीवास श्रीपति श्रीमदंबरः श्रीधः श्रीसः श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्ष स्वंक्षतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उदीर्णः सरतश्चक्षुः रनीश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अरचिस्मानचितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो अमित विक्रमः कालनेमिनिहावीरः सौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेवः कामपाल कामी कान्तहृदागमः अनिर्देशो पुर्विष्णु वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मविद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवः प्रियः स्तोत्रम् स्तुतिस्तोतार्णप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सद्गतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासस्वया मुनः भूतावासो वासुदेवः सर्वासु निलयो नरः दर्पः दर्पदो द्रप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शदाननः एको नैकः सव कः किम् यद्दत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो धृताशिरचलश्चलः अमानी मानदो मान्यो लोकस्वामिति लोकदृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रप्रदम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्भेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुराभासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः
अर्को वाजसन श्रृंगि जयंतः सर्व विजयी सुवर्ण बिंदुरक्षोभ्य सुरवागेश्वरेश्वरः महाहृदौ महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोऽमृत वपु सर्वज्ञः सर्वतो मुखः सुलभ सुरत सिद्ध शत्रुतापनः न्यग्रोधो दुम्बरोऽश्वत्थ चाणुरान्ध्र निषूदनः सहस्रार्चिः सप्तदेवः सप्तेधा सप्तवाहन अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहद्कृशस्थूलो गुणभृन्निर्गुणो महान् अद्रुतस्वद्रुतस्वास्य प्राग्वंशो वंशवर्धन भारभृत्कथितो योगी योगि सः सर्वकामदः आश्रमश्रमणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्ह प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचि हृद्विभुः रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तहुद्बुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनात् सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वक्सि दक्षिणः अरौद्रः कुण्डली चक्रि विक्रमूर्जितशासनः शब्दादिकः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिडम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणोदुश्रुतीः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्री इतमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभुर्भुवो लक्ष्मी सुवीरोरुचिरङ्गदः जननो जनजनमादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्राणवप्पणः प्रमाणम् प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भुवः स्वसरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृद्यज्ञि यज्ञभुक् यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नादमेव च आत्मयोनिः स्वयम् जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितिशः पापनाशनः शङ्खभृन्नन्दकी चक्रि सारङ्धनुवागदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति इतीदम् कीर्तनीयस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानाम् अशेषेण प्रकीर्तितम् य इदम् शृणुयान्नित्यम् यश्चापि परिकीर्तयेत् नाशुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगोः ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् क्षुद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानुवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलम् ज्ञाति प्राधान्यमेव च अचलाम् श्रियमाप्नोति श्रियप्राप्नोत्तमम् न भयम् क्वचिदाप्नोति वीर्यम् तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येत् आपन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यम् भक्ति समन्वितः
वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्व पाप शुद्धात्मा यान्ति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभम् विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयम् नैवोपजायते इमं स्तवमधीयान श्रद्धा भक्ति समन्वितः युज्येत् आत्मसुख क्षान्ति श्रीद्रुति स्मृति कीर्तिभिः न क्रोधो न च मात्सर्यम् न लोभो नाशुभा मतिः भवन्ति कृत पुण्यानाम् भक्तानाम् पुरुषोत्तमे द्यौ स चन्द्रार्क नक्षत्र खम्बिशोभुर्महोदरिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुर गन्धर्वम् सयक्षोरग राक्षसम् जगद्वसे वर्ततेदम् कृष्णस्य सचराचरम् इन्द्रियाणि मनो बुद्धि सत्त्वम् तेजो बलम् धृतिः वासुदेवात्मकान्याहु क्षेत्रम् क्षेत्रज्ञेव च सर्वागमानमाचारः प्रथमम् परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमम् चेदम् जगन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च वेदः सहस्राणि विज्ञानम् एतत् सर्वम् जनार्दनात् एको विष्णुर्महद्भूतम् पृथग् भूतान्यनेकशः त्रिलोकान्व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमम् स्तवम् भगवतो विष्णुर्व्यासेन कीर्तितम् पठेद इच्छेत् पुरुषः श्रेय प्राप्तुम् सुखानि च विश्वेश्वरम् अयम् देवम् जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तम भक्तानामनुरक्तानाम् त्राता भव जनार्दन श्रीभगवानुवाच यो माम् नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशय नमोऽस्त्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुभावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः नमः कमलनाभाय नमस्ते जलशायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते वासनाद्वासुदेवस्य वासितम् भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते नमो ब्रह्मण्यदेवाय गोब्राह्मण्यहिताय च जगद्भिताय कृष्णाय गोविन्दाय नमो नमः आकाशात्पतितम् तोयम् यथा गच्छति सागरम् सर्वदेव नमस्कार केशवम् प्रति गच्छति एषः निष्कण्टकः पन्थ यत्र सम्पूज्यते हरिः कुपथम् तम् विजानीयात् गोविन्दरहितागमम् सर्ववेदेषु यत्पुण्यम् सर्वतीर्थेषु यत्फलम् तत्फलम् समवाप्नोति स्तुत्वा देवम् जनार्दनम् यो नरः पठते नित्यम् त्रिकालम् केशवालये द्विकालम् एककालम् वा क्रूरम् सर्वम् व्यपोहति दह्यन्ते रिपुमस्तस्य सौम्यः सर्वे सदाग्रहः विलीयन्ते च पापानि स्तवे अस्मिन् प्रकीर्तिते येन ध्यातः श्रुतो येन येनायम् पठ्यते स्तवः दत्तानि सर्वदानानि सुराः सर्वे समर्चिताः इह लोके परेवापि न भयम् विद्यते क्वचित् नाम्नाम् सहस्रम् योधीते द्वादश्याम् मम सन्निधौ शनैर्दहति पापानि कल्पकोटिशतानि च अश्वत्थ सन्निधौ पार्थ तुलसी सन्निधौ तथा पठेन्नाम सहस्रम् तु गवाम् कोटिफलम् लभेत् शिवालये पठेन्नित्यम् तुलसीवनसंस्थितः नरो मुक्तिम् अवाप्नोति
चक्रपाणिर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति। वनमाली गदीशांगी शंखी चक्री च नंदकी श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु। वनमाली गदीशांगी शंखी चक्री च नंदकी श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु। इति श्रीमन्महाभारते शतसहस्रायां संहितायां वैयासिक्याम् अनुशासनिके पर्वणि दान धर्मे भीष्म युधिष्ठिर संवादे श्रीविष्णो दिव्य सहस्रनाम स्तोत्रम संपूर्णम। श्री कृष्ण चंद्र भगवान की जय। श्री संत राम महाराज की जय।